నారాయణీయం దశకం 55 అథవారిణి ఘోరతరం ఫణినం ప్రతివారయితుం కృతధీర్భగవన్ ధృతమారిధతీరగణీపతరుం విషమారుతశోషితపర్ణచయం అధిరుహ్య పదాంబురుహేణ చ తం నవపల్లవతుల్యమనోజ్ఞరుచా హ్రదవారిణి దూరతరం న్యపతః పరిగూర్ణితఘోరతరంగగణే భువనత్రయభారభృతో భవతో గురుభారవికంపి విజృంభిजला परिमज्जयति स्म धनुःशतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परिक्षुभितः भ्रमितोदरवारिणिनादपरैः उदकादुदगादुरघाधिपतिस्त्वदुपान्तमशान्तरुषान्तमनाः फणिशृङ्गसहस्रविनिसृमरज्वलदग्निकणोग्रविशाम्बुधरम् पुरतः फणिनं समलोकयथा बहुशृङ्गिनमञ्जनशैलमिव ज्वलदक्षिपरीक्षरदुग्रविशस्वसनोष्मभर महाभुजगः परिदस्य भवन्तमनन्तबलं समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे व्रजगेहतलेप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशामवलोक्य जिहासु शुजीवपरम् फणिबन्धनमासु विमुच्य जवा दुदगम्यतः सजुषा भवता अधिरुह्य ततः फणिराजफणान् नृते भवता मृदुपादरुचा कलसिञ्जितनोपुरमञ्जुमिला करकङ्कणसङ्कुलसङ्क्वणितं जहृषुः पशुपास्तु तुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समां त्वमदान्तगदात्